ఓం శ్రీమాత్రే నమః. ఆదిశంకరాచార్యులు రచించినటువంటి సౌందర్యలహరిలోని 71వ శ్లోకం నుంచి 80వ శ్లోకం వరకు ఈరోజు మనము నేర్చుకుందామా. మరి నఖానాముద్యోతైః నవనలినరాగం విహసతాం कराणान्ते कान्तिं कथय कथयामः कथमु मे कयाचिद्वा साम्यं भजतु कलया हन्तकमलं यदि क्रीडर्लक्ष्मीचरणतललाक्षारसचनं समं देवी स्कन्दद्विपवदनपीतं स्तनयुगं तवेदं नक्केदं हरतु सततं प्रस्नुतमुखं यदालोक्याशङ्काकुलितहृदयो हासजनकः स्वकुम्भौ हेरम्बः परिमृशति हस्तेन जडिति अमोते वक्षौजौ अमृतरसमाणिक्यकुतुपौ न सन्देहास्पन्दो नगपतिपताके मनसि नः पिबन्तौ तौ यस्मात्विदितवधू सङ्गरसिकौ कुमारावद्यापि द्विरवदनक्रौञ्चदलनौ वहत्यम्बस्तम्भे रमदनुजकुम्भप्रकृतिभिः समारब्धां मुक्तामणिभिरमलां हारलतिकां कुचाभोगो बिम्बाधरुरुचिभिरन्तस्य बलितां प्रतापव्यां मिश्रां पुरदमहितु कीर्तिमिव ते तव स्तन्यं मन्ये धरणिधरकन्ये हृदयतः पयःपारावारः परिवहति सारस्वतमिव दयावत्या दत्तं द्रविडशिशुरास्वाद्य तव यत् कवीनां प्रौढानामजनिकमनीय कवयिता हरक्रोधज्वालावलिभिरवलीडेन वपुषा गभीरे तेनाभिसरसि कृतसङ्गो मनसि जः समुत्तस्थौ तस्माच्चलतनये धूमलतिका जनस्तां जानीते तव जननि रोमावलिरिति यदेतत्कालिन्दी तनुतरतरङ्गाकृतिशिवे कृशे मध्ये किञ्चित् जननि तव यद्भाति सुधियां विमर्धादन्योन्यं कुचकलशयोरन्तर्गतं तनूभूतं व्योमा प्रविशदिवनाभिं कुहरिणी स्थिरो गङ्गावर्तः स्तनमुकुलरोमावलिलता कलावालं कुण्डं कुसुमशरतेजोहुतभुजः रतिर्लीलागारं किमपि तविनाभिर्गिरिसुते बिलद्वारं सिद्धे गिरिशनयनानां विजयते निसर्गक्षीणस्य स्तनतटभरेण क्लमजुषो न मन्मूर्ते नारीतिलकशनक्रैस्तुट्यत इव चिरन्ते मध्यस्य त्रुटिततटिनीतेरतरुणा समावस्थास्तेन्मो भवतु कुशलं शैलतनये कुचौ सद्यस्विध्यत्तटघटितकूर्पासबिदुरौ कषन्तौ दोर्मूले कनककलशाभौ कलयता तव त्रातुं भङ्गातलमिति वलग्नं तनुभुवा त्रिधा नद्धं देवी త్రివలిలవలి వల్లిభిరవా. ఈ రోజుటితో 80 శ్లోకాలు కూడా కంప్లీట్ అయ్యింది. అందరూ కూడా సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, కామెంట్స్ పెట్టండి. జై శ్రీమన్నారాయణ.